वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा गुरुब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्मा तस्मै श्री गुरवे नमः। शरदा शरदाम्भोज वदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिः सन्निधिं क्रियात्। वागर्धाविव सम्पृक्तौ वागर्धप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। ಓಂ ಗಂ ಗಣಪತಯೇ ನಮಃ ಸದ್ಗುರುವೇ ನಮಃ ಶ್ರೀ ಮಹಾಸರಸ್ವತ್ಯೈ ನಮಃ శ్రీమాత్రే నమః. ఓం నమః శివాయ. మనము శివానంద లహరి నేడు కేటాయించుకున్నటువంటి 9 శ్లోకాలు అనగా 55వ శ్లోకం నుంచి 63వ శ్లోకం వరకు చెప్పుకోవడానికి ప్రయత్నం చేద్దాం. आद्यायामित तेजसे श्रुतिपदैर्वेदाय साध्यायते विद्यानन्दमयात्मने त्रिजगतः संरक्षणोद्योगिने ध्येयायाखिलयोगिभिः सुरगणैः गेयाय मायाविने सम्यक् ताण्डव सम्भ्रमाय जटिने सेयं नतिः संभवे. श्रीमात्रे नमः. ओम नमः शिवाय. नित्याय त्रिगुणात्मने पुरजिते कात्यायिनी श्रेयसे सत्यायादिकुटुम्बिने मुनिमनः प्रत्यक्षचिन्मूर्तये मायासृष्टजगत्त्रयाय सकलाम्नायान्तसञ्चारिणे सायं ताण्डव सम्भ्रमाय जटिने सेयं नतिः संभवे. श्रीमात्रे नमः. ओम नमः शिवाय. नित्यं स्वोदरपोषणाय सकलान् उद्दिश्य वित्ताशया व्यर्थं पर्यटनं करोमि भवतः सेवां न जाने विभो. मज्जन्मान्तरपुण्यपाकबलतस्त्वं सर्वान्तरः तिष्ठस्येव हि तेन वा पशुपते ते रक्षणीयोऽस्म्यहम्. श्रीमात्रे नमः. ओम नमः शिवाय. एको वारिजबान्धवः क्षितिनभो व्याप्तं तमो मण्डलं भीत्वा लोचनगोचरोऽपि भवति त्वं सूर्यप्रभः वेद्यं किं न भवस्यहो घनतरम् कीदृग्भवेन्मत्तमः तत्सर्वं व्यपनीयते पशुपते साक्षात् प्रसन्नो भव. श्रीमात्रे नमः. ओम नमः शिवाय. हंसः पद्मवनं समीच्छति यथा
नीलाम्बुदं चातकः कोकः कोकनदप्रियं प्रतिदिनं चन्द्रं चकोरस्तथा चेतो वाञ्छति मामकं पशुपते चिन्मार्गमृग्यं विभो गौरीनाथ भवत्पदाब्जयुगलं कैवल्यसौख्यप्रदम्। श्रीमात्रे नमः। ओं नमः शिवाय। रोधस्थोयहृतश्रमेण पथिकश्चायां तरोर्वृष्टितो भीतः स्वस्थगृहं गृहस्थमतिधिर्दीनः प्रभुं धार्मिकम् दीपं सन्तमसाकुलश्च शिखिनं सीतावृतस्त्वं तथा चेतः सर्वभयापहं व्रजसुखं शम्भोः पदाम्भोरुहम्। श्रीमात्रे नमः। ओं नमः शिवाय। अंकोलं निजबीजसन्ततिरयस्कान्तोपलं सूचिका సంతతి అయస్కాంతోపలం సూచిక అట్లా కూడా చెప్పుకోవచ్చు. సాధ్వీ నైజ విభుం లతాక్షితిరుహం సింధు సరిద్వల్లభం प्राप्नोतीह यथा तथा पशुपतेः पादारविन्दद्वयं चेतो वृत्तिरुपेत्यतिष्ठति सदा सा भक्तिः इत्युच्यते इति उच्यते అని. శ్రీమాత్రే నమః. ఓం నమః శివాయ. ఆనందాశ్రుభిరాతనోతి పులకం నైర్మల్యతశ్చాదనం వాచా శంఖముఖే స్థితైశ్చ జఠరా పూర్తిం చరిత్రామృతైః रुद्राक्षैर्हसितेन देववपुषो रक्षां भवद्भावना पर्यङ्के विनिवेश्य भक्तिजननी भक्तार्भकं रक्षति. श्रीमात्रे नमः. ओं नमः शिवाय. భక్తార్భకం రక్షతి అంటే అవచ్చు. మార్గావర్తిత పాదుకా పశుపతేరంగస్య కూర్చాయతే గండూషాంబునిషేచనం పురరిపోః దివ్యాభిషేకాయతే किञ्चिद्भक्षितमांसशेषकबलं नव्योपहारायते भक्तिः किं न करोत्यहो वनचरो भक्तावतंसायते. श्रीमात्रे नमः. ओं नमः शिवाय. सद्गुरवे नमः. शुभं भूयात्.